प्रातः परब्रह्मणः प्रातः स्मरामि हृदि संस्फुरधात्मतत्त्वं सच्चित्सुखं परमहं सगतिं तुरीयं यस्वप्नजागरसुषुप्तिमवैति नित्यं तद्ब्रह्मनिष्कलमहं न च भूतसङ्गः प्रातर्पचामि मनसो वचसामगम्यं वाचो विभान्ति निखिला यदनुग्रहेण यं नेति नेतिवचनैर्निगमा अवोचुः तं देवदेवमजमच्युतमाहुरग्र्यं प्रातर्नमामि तमस परमार्कवर्णं पूर्णं सनातनपदं पुरुषोत्तमाख्यं यस्मिन्निधं जगदशेषमशेषमूर्तौ रज्ज्वाम्भुजङ्गम इव प्रतिभासितं वै श्लोकत्रयमिदं पुण्यं लोकत्रयविभूषणं प्रातःकाले पटेध्यस्तु स गच्छत् परमं पदम् इति श्री आदिशङ्कराचार्यविरचिता प्रातः सम्पूर्णम्